सम्प्राप्तो मथुरां दिनार्धविगमे तत्रान्तरस्मिन् वसन् आरामे विहिताशनः सखिजनैर्यातः पुरीमीक्षितुं प्रापो राजपथं चिरश्रुतिधृतव्यालोककौतूहल स्त्रीपुंसोद्यदगण्यपुण्यनिगलैः आकृष्यमाणोऽनु किं त्वत्पादद्युतिवत्सरागसुभगाः त्वन्मूर्तिवद्योषितः सम्प्राप्ता विलसत्पयोधररुचो लोला भवदृष्टिवत् हारिण्यस्त्वदुरस्थलीवदयिते मन्दस्मितप्रौढिवत् नैर्मल्योल्लसिताः कचौघरुचिवद्भ्राचत्कलापाश्रिता तासामाकलयन्नपाङ्गवलनैः मोदं प्रहर्षाद्भुतव्यालोलेषु जनेषु तत्र रजकं कञ्चित् पटिं प्रार्थयन् कस्ते दास्यति राजकीयवसनं याहीति तेनोदितः सद्यस्तस्य करेण शीर्षमहृताः सोऽप्यापपुण्यां गतिम्। भूयो वायकमेकमायतमतिं तोषेण वेशोचितं दाश्वांसं स्वपदं निनेथ सुकृतं को वेद जीवात्मनां मालाभिस्तबकैः स्तवैरपि पुनर्मालाकृतामानितो भक्तिं तेन वृतां दिदेशिथ परां लक्ष्मीं च लक्ष्मीपते कुब्जामब्जविलोचनां पथि पुनर्दृष्ट्वाङ्गरागे तया दत्ते साधु किलाङ्गरागमददाः तस्या महान्तं हृदि चित्तस्थां रुजुतामथ प्रथयितुं गात्रेऽपि तस्या स्फुटं गृह्णन् मञ्जुकरेण तामुदनयः तावज्जगत्सुन्दरीं तावन्निश्चितवैभवास्तव विभो नात्यन्तपापा जनाः यत्किञ्चिद्ददते स्म शक्त्यनुगुणं ताम्बूलमाल्यादिकं गृह्णानः कुसुमादिकिञ्चन तदा मार्गे निबद्धाञ्जलिः आतिष्ठं बतः यतोऽद्य विपुलामार्तिं व्रजामि प्रभो एष्यामीति विमुक्तयापि भगवन् आलेपदात्र्या तया दोरात्कातरया निरीक्षितगतिः त्वं प्राविशो गोपुरम् आघोषानुमितत्वदागममहाहर्षोल्लसद्देवकी वक्षोजप्रगलत्पयोरसमिषात् त्वत्कीर्ति अन्तर्गता आविष्टो नगरीं महोत्सववतीं कोदण्डशालां व्रजन् माधुर्येण तु तेजसानुपुरुषैः दूरेण दत्तान्तरः स्रग्भिर्भूषितमर्चितं वरधनुर्मामेति वादात् पुरः प्रागृह्णाः समरोपयः किल समाक्रां क्षीरभां क्षीरपि श्वः कंसक्षपणोत्सवस्य पुरतः प्रारम्भतोर्योपमः चापध्वंसमहाध्वनिस्तव विभो देवानरोमाञ्चयत् कंसस्यापि च वेपथुस्तदुदितः। कोदण्डखण्डद्वयी चण्डाभ्याहत रक्षिपूरुषरवैः उत्कोलितो भूत्वया शिष्टैर्दुष्टजनैश्च दृष्टमहिमा प्रीत्या च भीत्या ततः सम्पश्यन् पुरसम्पदं प्रविचरन् सायं गतो वाटिकां श्रीदाम्ना सह राधिका विरहजं खेदं वदन् प्रस्वपन् आनन्दन् अवतारकार्यघटनाद् वातेश संरक्ष माम्। प्रातः सन्त्रस्तभोजक्षितिपतिवचसा प्रस्तुते मल्लतोर्ये सङ्घे राज्ञां च मञ्चानभिययुषि गते नन्दगोपेऽपि हर्म्यं कंसे सौधाधिरूढे त्वमपि सह बलः सानुगश्चारुवेशो रङ्गद्वारं गतो भोः कुपितकुवलया पीडनागावलीढम्। श्रीकृष्णाय परब्रह्मणे नमः। नारायण अखिलगुरो भगवन्नमस्ते।